संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठों में हम लट लकार के बारे में जानकारी प्राप्त कर रहे थे। इस पाठ में दूसरे लकार के बारे में परिचय प्राप्त करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतीनां हार्दं स्वागतम्। पूर्वपाठे वयं लट्लकारस्य रूपाणि कथं भवन्ति, तेषां प्रयोगः कथं करणीयः इत्यपि ज्ञातवत्यः। अस्मिन् सन्दर्भे नूतनम् अंशमेकं जानीमः। तव नाम किम्? मम नाम वन्दना। त्वम् उत्तिष्ठ, आगच्छ, चषकं गृहाण, जलं पिब, एकं वाक्यं लिख। त्वं तदेव पठ। बालः पठति। उत्तमं। गच्छ, उपविश, परिशीलयन्तु। गच्छ, उत्तिष्ठ, आगच्छ, पठ, लिख, पिब इत्येतानि रूपाणि लोट्लकारस्य रूपाणि। लोट्लकारस्य रूपाणि कथं भवन्ति इति इदानीं जानीमः। अहम् इदानीं वद धातोः लोट्लकारस्य सर्वाणि रूपाणि लिखामि। पश्यन्तु, अत्र रूपाणि सन्ति। वदतु, वदतां, वदन्तु, वद, वदतं, वदत, वदानि, वदाव, वदाम। अहम् एतानि रूपाणि पाठयामि, भवत्यः वदन्तु। वदतु, वदतां, वदन्तु। वदतु, वदतां, वदन्तु। वद, वदतं, वदत। वद, वदतं, वदत। वदानि, वदाव, वदाम। वदानि, वदाव, वदाम। भवत्यः इदानीं क्रीडधातोः एतेन क्रमेण रूपाणि वदन्ति वा? आम्, वदामः। वदन्तु। क्रीडतु, क्रीडतां, क्रीडन्तु। क्रीड, क्रीडतं, क्रीडत। क्रीडामि, क्रीडाव, क्रीडाम। समीचीनम्। इदानीम् एतेषां रूपाणां वाक्ये प्रयोगः कथम् इति जानीमः। भवान् सत्यं वदतु। भवन्तौ सत्यं वदताम्। भवन्तः सत्यं वदन्तु। त्वं सत्यं वद। युवां सत्यं वदतम्। यूयं सत्यं वदत। अहं सत्यं वदानि। आवां सत्यं वदाव। वयं सत्यं वदाम। एतेन क्रमेण लिख धातोः सर्वाणि रूपाणि उपयुज्य
क्रमशः वाक्यं वदन्ति वा? अस्तु वदामः। वदतु। सः लिखतु, तौ लिखताम्, ते लिखन्तु, त्वं लिख, युवां लिखतम्, यूयं लिखत, अहं लिखामि, आवां लिखाव, वयं लिखाम। वस्तुतः वदतु वदतात्, वद वदतात् इति अन्यदपि रूपद्वयम् अस्ति, किन्तु व्यवहारार्थम् एतानि रूपाणि पर्याप्तानि। पठ, लिख आदि लोट लकार का रूप है। लोट लकार के रूप कैसे बनते हैं ये अभी आपने देखा। अत्र कश्चन अभ्यासः अस्ति। एतेषु वाक्येषु लट्लकारस्य रूपाणि प्रयुक्तानि सन्ति। इदानीं भवत्यः लोट्लकारे रूपाणि उपयुज्य एतानि वाक्यानि वदन्तु। यथा छात्रः प्रश्नं पृच्छति। भवत्यः वदन्तु, छात्रः प्रश्नं पृच्छतु। वदन्तु। प्रश्नं पृच्छतु। अध्यापकः शिष्यं सूचयति। अध्यापकः शिष्यं सूचयतु। बालः हस्तं प्रक्षालयति। बालः हस्तं प्रक्षालयतु। शिष्यः गुरुं पूजयति। शिष्यः गुरुं पूजयतु। अहं मालां धारयामि। अहं मालां धारयामि। सीता रोटिकां खादति। सीता रोटिकां खादतु। बालिका सखीं निन्दति। बालिका सखीं निन्दतु। बालकः दुर्गुणं त्यजति। बालकः दुर्गुणं त्यजतु। त्वं पत्रं प्रेषयसि। त्वं पत्रं प्रेषय। नटः जनं मोदयति। नटः जनं मोदयतु। वयं सज्जनम् अनुसरामः। वयं सज्जनम् अनुसरामः। मित्रं कवितां लिखति। मित्रं कवितां लिखतु। उत्तमं। बहु समीचीनतया एतानि वाक्यानि उक्तवत्यः। लट लकार रूपों के स्थान में लोट लकार रूपों का प्रयोग करके वाक्य कैसे बनाना ये अभी आपने जान लिया है। विद्यादिषु अर्थेषु लोट्लकारस्य प्रयोगः अस्ति। वयं प्रार्थनायाम् आज्ञायां च अस्य प्रयोगं कुर्मः। इदानीं भवत्यः एकम् एकं वाक्यं वदन्तु यत्र लोट्लकारस्य प्रार्थनार्थे रूपाणि भवेयुः। यथा भवती अत्र आगत्य उपविशतु। भवत्यः कृपया हसन्तु। भवन्तः उक्तं शृण्वन्तु। एवं भवत्यः वाक्यानि वदन्ति वा? अस्तु। वदतु। भवन्तः अत्रैव वसन्तु। कृपया भवन्तः कोपं मा कुर्वन्तु। कृपया भवन्तः भाषणं मा कुर्वन्तु। कृपया भवती पुष्पम् अवचिनोतु। कृपया भवन्तौ एकं गीतं गायताम्। भवत्यः हसन्मुख्यः भवन्तु। कृपया भवती आज्ञां ददातु। कृपया भवत्यः शृण्वन्तु। कृपया भवन्तः मौनेन उपविशन्तु। भवती श्लोकं वदतु। भवती नृत्यतु। उत्तमम्।
कृपया भवन्तः पाठं पठन्तु। समीचीनं। भवत्यः सम्यक् वाक्यानि उक्तवत्यः। विधि आदि अर्थों में लोट लकार का प्रयोग होता है। अभी आपने जो देखा उसमें तो प्रार्थना के रूप में लोट लकार का प्रयोग किया गया है। इदानीम् अन्यप्रकारेण अस्य प्रयोगं कुर्मः। आज्ञार्थे अस्य प्रयोगः एवं भवति यथा पूर्णिमे त्वम् उत्तिष्ठ, त्वं शीघ्रम् आगच्छ, युवां पाठं पठतम्, यूयं मा हसत, यूयं सत्कार्याणि कुरुत। इदानीं भवतीषु एका अन्याम् उद्दिश्य एकाम् आज्ञां करोतु। हे सखी, त्वं चित्रं पश्य। हे ममते, गृहपाठं लिख। भगिनी, त्वम् इतः धाव। हे शोभे, भारतमातरं प्रणम। त्वं पत्रं लिख। हे सखी, वस्त्रं पुटीकुरु। समीचीनम्। अरे दिव्ये, त्वं भोजनं कुरु, त्वं परिवेशय। हे चैतन्ये, त्वं मा तर्जय। हे सुप्रिये, तूष्णीं तिष्ठ। हे बालिके, संस्कृतं वद। हे अर्पणे, त्वम् आकाशं पश्य। आज्ञा, इस अर्थ में लोट लकार का प्रयोग इन वाक्यों में किया गया था। केषाञ्चित् धातूनां रूपाणि भिन्नानि भवन्ति, किञ्चित् विशिष्टानि अपि। अहं लिखामि। कृ धातुः अस्ति। कृ धातोः रूपाणि एवं भवन्ति। करोतु, कुरुतां, कुर्वन्तु, कुरु, कुरुतं, कुरुत, करवाणि, करवाव, करवाम। अनेन क्रमेण प्रयोगं कर्तुं शक्यते। इदानीं भवत्यः प्रयोगं कुर्वन्ति वा? भवती वदतु। यूयं सत्कार्यं कुरुत। अहं किं करवाणि? आवां सेवां कुरु। आवां सेवां करवाव। आवां सेवां करवाव। समीचीनम्। त्वं हास्यं कुरु। वयं कार्यं करवाम। भवन्तः केवलम् आज्ञां मा कुर्वन्तु। समीचीनम्। एवं दा धातोः रूपाणि इतोपि भिन्नानि भवन्ति। पुनः केषाञ्चित् धातूनां रूपाणि इतोपि विशिष्टानि भवन्ति। अहमेव कानिचन वाक्यानि वदामि। यथा त्वं दण्डं गृहाण, त्वं भिक्षां देहि, त्वं सङ्गीतं शृणु, त्वं विषयस्य अर्थं सम्यक् जानीहि, त्वं विषयं जानीहि। एवं भिन्नानि भिन्नानि रूपाणि भवन्ति। एतादृशानां प्रयोगे अतीव जागरूकता आवश्यकी। अस् धातोः प्रथमपुरुषस्य रूपद्वयं सर्वदा अस्माभिः प्रयुक्तं भवति। तदिदानीं पश्यामः। अस्तु, सन्तु। एतयोः वाक्ये प्रयोगः कथम् इति इदानीं पश्यामः। अहम् इदानीं निवेदनं करोमि। भवत्यः उत्तरं वदन्तु। भवती क्रीडतु।
अस्तु अहं क्रीडामि। भवती संगीतं शृणोतु। अस्तु अहं सङ्गीतं शृणोमि। भवती नृत्यतु। अस्तु अहं नृत्यामि। भवती असत्यं मा वदतु। अस्तु अहं सत्यं वदामि। समीचीनं। सन्तु इत्यस्य प्रयोगः कथम् इति कानिचन वाक्यानि वदामः। सर्वाः सज्जाः सन्तु। सर्वाः हसन्मुख्यः सन्तु। सर्वाः विवेकिन्यः सन्तु। सर्वाः जागरूकाः सन्तु। सर्वे भारतीयाः देशभक्ताः सन्तु। सर्वे सज्जनाः सन्तु। सर्वाः भोजनाय सज्जाः सन्तु। समीचीनम्। सर्वेऽपि सुखिनः सन्तु। सर्वे सन्तु निरामयाः। समीचीनं समीचीनम्। एतं श्लोकं भवत्यः जानन्ति किम्? आम् जानीमः। लेखनाय लेखनी अस्तु वा अङ्कनी अस्तु वा? लेखनी अस्तु। उष्णकाले धारणाय कौशेयवस्त्रम् अस्तु वा कार्पासवस्त्रम् अस्तु वा? कार्पासवस्त्रम् अस्तु। भक्षणाय मोदकम् अस्तु वा पोलिका अस्तु वा? द्वयमपि अस्तु। समीचीनं। चतुराः सन्ति। ताडनानि सन्तु वा? पश्यन्तु, अत्र सामान्यदोषः एवं भवति। यतः ताडनानि इति बहुवचनं रूपम्, अत्र क्रियापदस्य अपि बहुवचनरूपम् अपेक्षितम्। अतः ताडनानि मा सन्तु। पुनः वदन्तु, ताडनानि मा सन्तु। वयमिदानीम् एकं सुभाषितं शृणुमः। न देवो विद्यते काष्ठे न देवो विद्यते काष्ठे न पाषाणे न मृण्मये न देवो विद्यते काष्ठे न पाषाणे न मृण्मये भावे हि विद्यते देवः भावे हि विद्यते देवः तस्माद् भावो हि कारणम् तस्माद् भावो हि कारणम् न देवो विद्यते काष्ठे न पाषाणे न मृण्मये भावे विद्यते देवः तस्माद् भावो हि कारणम् तस्माद् भावो हि कारणम् सुभाषितस्य अर्थः एवमस्ति। वस्तुतः देवः पाषाणमूर्तौ काष्ठमूर्तौ अथवा मृण्मयमूर्तौ एव भवति इति नास्ति नियमः। यस्य यत्र देवबुद्धिः सः तत्र देवं पश्यति। यदि पाषाणमूर्तौ भावं स्थापयति तर्हि सः तत्र देवं पश्यति।
एवमेव अन्यमूर्तिविषये अपि। अतः अस्माकं भावना एव प्रधाना, न तु मूर्तिः इति अस्य तात्पर्यम्। मनुष्य काष्ठ का, पत्थर का या मिट्टी का मूर्ति बनाकर उसे भगवान समझता है, लेकिन भगवान उनमें नहीं होता। भगवान तो होता है भक्त की मन की भावना में। इसीलिए भावना सर्वप्रधान है। कस्मिंश्चित् ग्रामे काचित् वृद्धा आसीत्। वृद्धायाः एकः एव पुत्रः आसीत्। माता पुत्रः च अतीव दयापरौ आस्ताम्। कदाचित् वृद्धा रुग्णा जाता। सा पुत्रम् उक्तवती, औषधनिर्माणार्थं लोध्रवृक्षस्य त्वचम् आनयतु, वने लोध्रवृक्षः अस्ति इति। मातुः वचनं श्रुत्वा पुत्रः परशुं गृहीत्वा वनं गतवान्। लोध्रवृक्षं दृष्टवान् च। परशुना लोध्रवृक्षस्य त्वचं निष्कास्य गृहम् आगतवान्। वृद्धा तया औषधं सज्जीकृतवती। औषधसेवनेन वृद्धा स्वस्था जाता। कानिचन दिनानि अतीतानि। कदाचित् वृद्धा पुत्रस्य श्वेतवस्त्रं रक्तरञ्जितं दृष्टवती। आतङ्केन पुत्रं पृष्टवती, वत्स, भवतः श्वेतवस्त्रं रक्तरञ्जितं जातं, किमभवत् इति। तदा पुत्रः किमपि न उक्तवान्। पुनः माता सानुरोधं पृष्टवती, किमभवत् वदतु इति। तदा पुत्रः उक्तवान्, मातः, तस्मिन् दिने भवती लोध्रवृक्षस्य त्वचम् आनेतुं वनं प्रेषितवती। वृक्षछेदनसमये तस्य वृक्षस्य कियती वेदना स्यात् इति मम मनसि एव विचारः उत्पन्नः। यतः वृक्षः वक्तुं न शक्नोति, किन्तु निश्चयेन अपि वेदनाम् अनुभवति एव इति। अद्य अहं निश्चितवान् यत् तस्मिन् समये वृक्षस्य कियती वेदना स्यात् इति मया ज्ञातव्यम् इति। अतः शरीरस्य मम चर्म एव किञ्चित् निष्कासितवान्। तेन रक्तप्रवाहः आरब्धः। अतः मम श्वेतवस्त्रं रक्तरञ्जितम् अभवत् इति। पुत्रस्य वचनं श्रुत्वा मातुः नेत्राभ्याम् अश्रुप्रवाहः आरब्धः। पुत्रस्य दयागुणं ज्ञात्वा माता सन्तोषेण गाढम् आलिङ्गितवती। कथायाः अर्थः ज्ञातः खलु? आम्, ज्ञातः। धन्यवादः। नमो नमः। नमो नमः। इसी के साथ अब ये पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।